श्री विठ्ठल कवचम्। ॐ अस्य श्री विठ्ठल कवच स्तोत्र महामन्त्रस्य श्री पुरन्दर ऋषिः श्री गुरुः परमात्मा श्री विठ्ठलो देवता अनुष्टुप् छन्दः श्री पुण्डरीकवरद इति बीजं रुक्मिणी रमापतिरिति शक्तिः पाण्डुरङ्गेश इति कीलकं श्री विठ्ठल प्रीत्यर्थे श्री विठ्ठल कवच स्तोत्र जपे विनियोगः। अथ न्यासः। ॐ पुण्डरीकवरद इति अङ्गुष्ठाभ्यां नमः। ॐ श्री विठ्ठल पाण्डुरङ्गेश इति तर्जनीभ्यां नमः। ॐ चन्द्रभागा सरोवास इति मध्यमाभ्यां नमः। ॐ व्रजशक्तिदण्डधर इति अनामिकाभ्यां नमः। ॐ कलवंशरः क्रान्त इति कनिष्ठिकाभ्यां नमः। ॐ एनोनन्तकृन्ना मध्येय इति करतलकरपृष्ठाभ्यां नमः। एवं हृदयादि षडङ्गन्यासः। ध्यानं श्रीगुरुं विठ्ठलानन्दं परात्परजगत्प्रभुं त्रैलोक्यव्यापकं देवं शुद्धमत्यन्तनिर्मलं। सूत उवाच शिरो मे विठ्ठलः पातु कपोलौ मुद्गरप्रियः नेत्रयोर्विष्णुरूपी च वैकुण्ठो घ्राणमेव च मुखं पातु मुनिसेव्यो दन्तपङ्क्तिं सुरेश्वरः विद्याधीशस्तु मे जिह्वां कण्ठं विश्वेशवन्दितः व्यापको हृदयं पातु स्कन्धौ पातु सुखप्रदः भुजौ मे नृहरिः पातु करौ च सुरनायकः मध्यं पातु सुराधीशो नाभिं पातु सुरालयः सूरवन्द्यः कटिं पातु जानुनीकमलासनः जङ्घे पातु ऋषिकेशः पादौ पातु त्रिविक्रमः अखिलं च शरीरं मे पातां गोविन्दमाधवौ अकारो व्यापको विष्णु रक्षरात्मक एव च पावकः सर्वपापानां मकाराय नमो नमः तारकः सर्वभूतानां धर्मशास्त्रेषु गीयते पुनातु विश्वभुवना त्वोङ्काराय नमो नमः मूलप्रकृतिरूपाय महामाया च वैष्णवी तस्या बीजेन संयुक्तो यकाराय नमो नमः वैकुण्ठाधिपतिः साक्षात् वैकुण्ठपददायकः वैजयन्ती समायुक्तो विकाराय नमो नमः स्नात सर्वेषु तीर्थेषु पूतो यज्ञादिकर्मसु पावनो द्विजपङ्क्तीनां टकाराय नमो नमः वाहनं गरुडो यस्य भुजङ्गशयनं तथा वामभागे च लक्ष्मीश्च लकाराय नमो नमः नारदादिसमायुक्तं वैष्णवं परमं पदं लभते मानवो नित्यं वैष्णवं धर्ममाश्रितः व्याधयो विलयं यान्ति पूर्वकर्मसमुद्भवः भूतानि च पलायन्ते मन्त्रोपासकदर्शनात् इदं षडक्षरं स्तोत्रं यो जपेश्रद्धयान्वितः विष्णुसायुज्यमाप्नोति सत्यं सत्यं न संशयः इति श्रीपद्मपुराणे सूतशौनकसंवादे विठ्ठलकवचम्।